अथ 12 सर्गः। ततः श्रुत्वा महाराजः कैकेय्या दारुणम् वचः चिन्तामभिसमापेदे मुहूर्तम् प्रतताप च। किम् नु मेयम् दिवा स्वप्नश्चित्तवोहोऽपि वा मम अनुभूतोपसर्गो वा मनसो वाप्युपद्रवः इति सञ्चिन्त्य तद्राजानाध्यगच्छत्तदा सुखम्। प्रतिलभ्य ततः संज्ञाम् कैकेयी वाक्यतापितः व्यथितो विक्लवश्चैव व्याघ्रीम् दृष्ट्वा यथा मृगः असंवृतायामासीनो जगत्याम् दीर्घमुच्छ्वसन् मण्डले पन्नगोरुद्धो मन्त्रैरिव महाविशः अहोधिगिति सामर्शो वाचमुक्त्वा नराधिपः मोहमापेदिवान् भूयः शोकोपहतचेतनः चिरेण तु नृपः संज्ञाम् प्रतिलभ्य सुदुःखितः कैकेयीमब्रवीत् क्रुद्धो निर्दहन्निव तेजसा नृशंसे दुष्टचारित्रे कुलस्यास्य विनाशिनी किम् कृतम् तव रामेण पापे पापम् मयापि वा सदा ते जननी तुल्याम् वृत्तिम् वहति राघवः तस्यैवम् त्वमनर्थाय किम् निमित्तमिहोद्यता त्वम् मयात्मविनाशाय भवनम् स्वम् निवेशिता अविज्ञानान्नृपसुता व्याला तीक्ष्णविषा यथा जीवलोको यदा सर्वो रामस्याह गुणस्तवम् अपराधम् कमुद्दिश्य त्यक्ष्यामीष्टमहम् सुतम् कौसल्याम् च सुमित्राम् च त्यजेयमपि वा श्रियम् जीवितम् चात्मनो रामम् न त्वेव पितृवत्सलम् परा भवति मे प्रीतिर्दृष्ट्वा तनयमग्रजम् अपश्यतस्तु मे रामम् नष्टम् भवति चेतनम् तिष्ठेल्लोको विना सूर्यम् सस्यम् वा सलिलम् विना न तु रामम् विना देहे तिष्ठेत्तु मम जीवितम् तदलम् त्यज्यतामेष निश्चयः पापनिश्चये अपि ते चरणौ मूर्ध्ना स्पृशाम्येष प्रसीद मे किमर्थम् चिन्तितम् पापे त्वया परमदारुणम् अथ जिज्ञाससे माम् त्वम् भरतस्य प्रिया प्रिये अस्तु यत्तत्त्वया पूर्वम् व्याहृतम् राघवम् प्रति समे ज्येष्ठसुतः श्रीमान् धर्मज्येष्ठ इतीव मे तत्त्वया प्रियवादिन्या सेवार्थम् कथितम् भवेत् तच्छ्रुत्वा शोकसन्तप्ता सन्तापयसि माम् भृशम् आविष्टासि गृहे शून्ये सा त्वम् परवशम् गता इक्ष्वाकूणाम् कुले देवि सम्प्राप्तः सुमहानयम् अनयोनय सम्पन्ने यत्र ते विकृता मतिः न हि किञ्चिदयुक्तम् वा विप्रियम् वा पुरा मम अकरोस्त्वम् विशालाक्षि तेन न श्रद्दधामि ते ननु ते राघवस्तुल्यो भरतेन महात्मना बहुशो हि स्म बाले त्वम् कथाः कथयसे मम तस्य धर्मात्मनो देवि वने वासम् यशस्विनः कथम् रोचयसे भीरु तव वर्षाणि 5 च अत्यन्तसुकुमारस्य तस्य धर्मे कृतात्मनः कथम् रोचयसे वासमरण्ये भृशदारुणे रोचयस्यभिरामस्य रामस्य शुभलोचने तव शुश्रूषमाणस्य किमर्थम् विप्रवासनम् रामो हि भरताद्भूयस्तव शुश्रूषते सदा विशेषम् त्वयि तस्मात्तु भरतस्य न लक्षये शुश्रूषाम् गौरवम् चैव प्रमाणम् वचनक्रिया कस्तु भूयस्तरम् कुर्यादन्यत्र पुरुषर्षभात् बहूनाम् स्त्रीसहस्राणाम् बहूनाम् चोपजीविनाम् परिवादोपवादो वा राघवेनोपपद्यते सान्त्वयम् सर्वभूतानि रामः शुद्धेन चेतसा गृह्णाति मनुजव्याघ्रः प्रियैर्विषयवासिनः सत्येन लोकान् जयति द्विजाम् दानेन राघवः गुरून् शुश्रूषया वीरो धनुषा युधिशात्रवान् सत्यम् दानम् तपस्त्यागो मित्रता शौचमार्जवम् विद्या च गुरुशुश्रूषा ध्रुवाण्येतानि राघवे तस्मिन्नार्जवसम्पन्ने देवि देवोपमे कथम् पापमाशंससे रामे महर्षि समतेजसी न स्मराम्यप्रियम् वाक्यम् लोकस्य प्रियवादिनः स कथम् त्वत्कृते रामम् वक्ष्यामि प्रियमप्रियम्
क्षमा यस्मिंस्तपस्त्यागः सत्यम् धर्मः कृतज्ञता अप्यहिंसा च भूतानाम् तमृतेका गतिर्मम मम वृद्धस्य कैकेयी गताम् तस्य तपस्विनः दीनम् लालप्यमानस्य कारुण्यम् कर्तुमर्हसि पृथिव्याम् सागराम् तायाम् यत्किञ्चिदधिगम्यते तत्सर्वम् तव दास्यामि मा च त्वम् मन्युमाविश अञ्जलिम् कुर्मि कैकेयी पादौ चापि स्पृशामि ते शरणम् भव रामस्य मा धर्मो मामिह स्पृशेत् इति दुःखाभिसन्तप्तम् विलपन्तमचेतनम् घूर्णमानम् महाराजम् शोकेन समभिप्लुतम् पारम् शोकार्णवस्याशु प्रार्थयम् तम् पुनः पुनः प्रत्युवाचाथ कैकेयी रौद्रतरम् वचः यदि दत्त्वा वरौ राजन् पुनः प्रत्यनुतप्यसे धार्मिकत्वम् कथम् वीरपृथिव्याम् कथयिष्यसि यदा समेता बहवस्त्वया राजर्षयः सह कथयिष्यन्ति धर्मज्ञ तत्र किम् प्रतिवक्ष्यसि यस्याः प्रसादे जीवामि या च मामभ्यपालयत् तस्याः कृता मया मिथ्या कैकेय्या इति वक्ष्यसि किल्बिषम् त्वम् नरेन्द्राणाम् करिष्यसि नराधिपा यो दत्त्वा वरमद्यैव पुनरन्यानि भाषसे शैब्यश्येन कपोतीये स्वमाम् सम्पक्षिणे ददौ अलर्कश्चक्षुषी दत्त्वा जगामगतिमुत्तमाम् सागरः समयम् कृत्वा न वेलामतिवर्तते समयम् मानृतम् कार्षीः पूर्ववृत्तमनुस्मरन् सत्त्वम् धर्मम् परित्यज्य रामम् राज्येऽभिषिच्य च सह कौसल्यया नित्यम् रन्तुमिच्छसि दुर्मते भवत्वधर्मो धर्मो वा सत्यम् वा यदि वा नृतम् यत्त्वया संश्रुतम् मह्यम् तस्य नास्ति व्यतिक्रमः अहम् हि विषमद्यैव पीत्वा बहुतवाग्रतः पश्यतस्ते मरिष्यामि रामो यद्यभिषिच्यते एकाहमपि पश्येयम् यद्यहम् राममातरम् अञ्जलिम् प्रतिगृह्णन्तीम् श्रेयो ननुमतिर्मम भरतेनात्मना चाहम् शपेते मनुजाधिपा यथा नान्येन तुष्येयमृते रामविवासनात् एतावदुक्त्वा वचनम् कैकेयी विररामः विलपन्तम् च राजानम् न प्रतिव्याजहारसा श्रुत्वा तु राजा कैकेय्या वाक्यम् परमशोभनम् रामस्य च वने वासमैश्वर्यम् भरतस्य च नाभ्यभाषत कैकेयीम् मुहूर्तम् व्याकुलेन्द्रियः प्रैक्षता निमिषो देवीम् प्रियामप्रियवादिनीम् ताम् हि वज्रसमाम् वाचमाकर्ण्य हृदया प्रियाम् दुःखशोकमयीम् श्रुत्वा राजा न सुखितोऽभवत् स देव्या व्यवसायम् च घोरम् च शपथम् कृतम् ध्यात्वा रामेति निःश्वस्यच्छिन्नस्तरुरिवापतत् नष्टचित्तो यथोन्मत्तो विपरीतो यथातुरः हृततेजा यथा सर्पो बभूव जगतीपतिः दीनयातुरया वाचा इति होवाच कैकेयी अनर्थमिममर्थाभम् केन त्वमुपदेशिता भूतोपहत चित्तेव ब्रुवन्ती माम् न लज्जसे शीलव्यसनमेतत्ते नाभिजानाम्यहम् पुरा बालायास्तद्विदानीम् ते लक्षये विपरीतवत् कुतो वा ते भयम् जातम् या त्वमेवम् विधम् वरम् राष्ट्रे भरतमासीनम् वृणीषे राघवम् वने विरमैतेन भावेन त्वमेतेनानृतेन च यदि भर्तुः प्रियम् कार्यम् लोकस्य भरतस्य च वृशंसे पापसङ्कल्पे क्षुद्रे दुष्कृतकारिणि किम् नु दुःखमलीकम् वा मयि रामे च पश्यसि न कथञ्चिदृते रामात् भरतो राज्यमावसेत् रामादपि हितम् मन्ये धर्मतो बलवत्तरम् कथम् द्रक्ष्यामि रामस्य वनम् गच्छेति भाषिते मुखवर्णम् विवर्णन्तु यथैवेन्दुमुपप्लुतम् ताम् तु मे सुकृताम् बुद्धिम् सुहृद्भिः सह निश्चिताम् कथम् द्रक्ष्याम्यपावृत्ताम् परैरिवहताम् चमूम् किम् माम् वक्ष्यन्ति राजानो नानादिभ्यः समागताः बालो बतायमैक्ष्वाकश्चिरम् राज्यमकारयत् यदा हि बहवो वृद्धा गुणवन्तो बहुश्रुताः
परिप्रक्ष्यन्ति काकुत्स्थम् वक्ष्यामीह कथम् तदा कैकेय्या क्लिश्यमानेन पुत्रः प्रव्राजितो मया यदि सत्यम् ब्रवीम्येतत् तदसत्यम् भविष्यति किम् माम् वक्ष्यति कौसल्या राघवे वनमास्थिते किञ्चैनाम् प्रतिवक्ष्यामि कृत्वा विप्रियमीदृशम् यदा यदा हि कौसल्या दासीवच्च सखीवच भार्यावद्भगिनीवच्च मातृवच्चोपतिष्ठति सततम् प्रियकामा मे प्रियपुत्रा प्रियम् वद न मया सत्कृता देवी सत्कारार्हा कृते तव इदानीम् तत्तपति माम् यन्मया सुकृतम् त्वयि अपथ्यव्यञ्जनोपेतम् भुक्तमन्नमिवातुरम् विप्रकारम् च रामस्य सम्प्रयाणम् वनस्य च सुमित्रा प्रेक्ष्य वैभीता कथम् मे विश्वसिष्यति कृपणम् बत वैदेही श्रोष्यति द्वयमप्रियम् माम् च पञ्चत्वमापन्नम् रामम् च वनमाश्रितम् वैदेही बत मे प्राणान् छोचन्ती क्षपयिष्यति हीना हिमवतः पार्श्वे किन्नरेणेव किन्नरी न हि राममहम् दृष्ट्वा प्रवसन्तम् महावने चिरम् जीवितुमाशंसे रुदन्तीम् चापि मैथिलीम् सा नूनम् विधवा राज्यम् सपुत्रा कारयिष्यसि सतीम् त्वामहमत्यन्तम् व्यवस्याम्यसतीम् सतीम् रूपिणीम् विषसंयुक्ताम् पीत्वेव मदिराम् नरः अनृतैर्बत माम् सान्त्वैः सान्त्वयन्ती स्म भाषसे गीतशब्देन संरुध्य लुब्धो मृगमिवावधीः अनार्य इति मामार्याः पुत्रविक्रायकम् ध्रुवम् विकरिष्यन्ति रथ्यासु सुरापम् ब्राह्मणम् यथा अहो दुःखमहो कृच्छ्रम् यत्र वाचः क्षमे तव दुःखमेवम् विधम् प्राप्तम् पुरा कृतमिवाशुभम् चिरम् खलु मया पापे त्वम् पापेनाभिरक्षिता अज्ञानादुपसम्पन्ना रज्जुरुद्बन्धनी यथा रममाणस्त्वया सार्धम् मृत्युम् त्वाम् नाभिलक्षये बालो रहसि हस्तेन कृष्णसर्पमिवास्पृशम् तम् तु माम् जीवलोकोऽयम् नूनमाक्रोष्टुमर्हति मया ह्यपितृकः पुत्रः समहात्मा दुरात्मना बालिशो बत कामात्मा राजा दशरथो भृशम् स्वीकृते यः प्रियम् पुत्रम् वनम् प्रस्थापयिष्यति वेदैश्च ब्रह्मचर्यैश्च गुरुभिश्चोपकर्षितः भोगकाले महत्कृच्छ्रम् पुनरेव प्रपत्स्यते नालम् द्वितीयम् वचनम् पुत्रो माम् प्रतिभाषितुम् सवनम् प्रव्रजेत्युक्तो बाढमित्येव वक्ष्यति यदि मे राघवः कुर्याद्वनम् गच्छेति चोदितः प्रतिकूलम् प्रियम् मे स्यान्न तु वत्सः करिष्यति राघवे हि वनम् प्राप्ते सर्वलोकस्यधिकृतम् मृत्युरक्षमणीयम् माम् नयिष्यति यमक्षयम् मृते मयि गते रामे वनम् मनुजपुङ्गवे इष्टे मम जने शेषे किम् पापम् प्रतिपत्स्यसे कौसल्या माम् च रामम् च पौत्रौ च यदि हास्यति दुःखान्यसहती देवी मामेवानुगमिष्यति कौसल्याम् च सुमित्राम् च माम् च पुत्रैस्त्रिभिः सह प्रक्षिप्य नरके सा त्वम् कैकेयी सुखिता भव मया रामेण च त्यक्तम् शाश्वतम् सत्कृतम् गुणैः इक्ष्वाकुकुलमक्षोभ्यमाकुलम् पालयिष्यसि प्रियम् चेद्भरतस्यैतद्रामप्रव्राजनम् भवेत् मा स्म मे भरतः कार्षीत्पेतकृत्यम् गतायुषः मृते मयि गते रामे वनम् पुरुषपुङ्गवे सेदानीम् विधवा राज्यम् सपुत्रा कारयिष्यसि त्वम् राजपुत्रि दैवेन न्यवसो मम वेश्मनि अकीर्तिश्चातुला लोके ध्रुवः परिभवश्च मे सर्वभूतेषु चावज्ञा यथा पापकृतस्तथा कथम् रथैर्विभुर्यात्वा गजाश्वैश्च मुहुर्मुहुः पद्भ्याम् रामो महारण्ये वत्सो मे विचरिष्यति यस्य चाहारसमये सूदाः कुण्डलधारिणः अहम् पूर्वाः पचन्ति स्म प्रसन्नाः पानभोजनम् स कथम् नु कषायाणि तिक्तानि कटुकानि च भक्षयन्वन्यमाहारम् सुतो मे वर्तयिष्यति
महार्हवस्त्रसम्बद्धो भूत्वा चिरसुखोचितः काषाय परिधानस्तु कथम् रामो भविष्यति कस्येदम् दारुणम् वाक्यमेवम् विधमपीडितम् रामस्यारण्यगमनम् भरतस्याभिषेचनम् धिगस्तु योषितो नाम शठाः स्वार्थपरायणाः न ब्रवीमि स्त्रियः सर्वा भरतस्यैव मातरम् अनर्थभावेऽर्थपरे नृशंसे ममानुतापाय निवेशितासि किमप्रियम् पश्यसि मन्निमित्तम् हितानुकारिण्यथवापि रामे परित्यजेयुः पितरोऽपि पुत्रान् भार्याः पतींश्चापि कृतानुरागाः कृत्स्नम् हि सर्वम् कुपितम् जगत् स्यात् दृष्ट्वैव रामम् व्यसने निमग्नम् अहम् पुनर्देवकुमाररूपमलङ्कृतम् तम् सुतमाव्रजन्तम् नन्दामि पश्यन्निव दर्शनेन भवामि दृष्ट्वैव पुनर्युवेव विना हि सूर्येण भवेत् प्रवृत्तिरवर्षता वज्रधरेण वापि रामम् तु गच्छन्तमितः समीक्ष्य जीवेन्न कश्चित्विति चेतना मे विनाशकामामहिताममित्रामावासयम् मृत्युमिवात्मनस्त्वा चिरम् बताङ्केन धृतासि सर्पी महाविशातेन हतोऽस्मि मोहात् मया च रामेण स लक्ष्मणेन प्रशास्तु हीनो भरतस्त्वया सह पुरम् च राष्ट्रम् च निहत्य बान्धवान् ममाहितानाम् च भवाभिहर्षिणी नृशंसवृत्ते व्यसनप्रहारिणि प्रसह्य वाक्यम् यदि हाद्य भाषसे न नाम ते तेन मुखात् पतन्त्यथो विशीर्यमाणा दशनाः सहस्रधा न किञ्चिदाहाहितमप्रियम् वचो न वेत्ति रामः परुषाणि भाषितुम् कथम् तु रामे ह्यभिरामवादिनि ब्रवीषि दोषान् गुणनित्यसम्मते प्रताम्य वा प्रज्वल वा प्रणश्य वा सहस्रशो वा स्फुटिताम् महीम् व्रज न ते करिष्यामि वचः सुदारुणम् ममाहितम् केकय राजपांसने क्षुरोपमाम् नित्यमसत्प्रियम् वदाम् प्रदुष्टभावाम् स्वकुलोपघातिनीम् न जीवितुम् त्वाम् विषहे मनोरमाम् दिधक्षमाणाम् हृदयम् सबन्धनम् न जीवितुम् मेऽस्ति कुतः पुनः सुखम् विनात्मजेनात्मवताम् कुतो रतिः ममाहितम् देवि न कर्तुमर्हसि स्पृशामि पादावपि ते प्रसीद मे स भूमिपालो विलपन्ननाथवत् स्त्रिया गृहीतो हृदयेति मात्रया पपातदेव्याश्चरणौ प्रसारितावुभावसम्प्राप्य यथातुरस्तथा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 12 सर्गः।